शिवोऽहम्। यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीनं स्वयं ज्योतिरात्मा शिवोऽहं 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 शिवोऽहम् शिवोऽहम्। महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवदान्यथा दैवतं नाभिजाने शिवोऽहं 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 शिवोऽहम् शिवोऽहम्। यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीनं स्वयं ज्योतिरात्मा शिवोऽहं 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 शिवोऽहम् शिवोऽहम्। महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवदान्यथा दैवतं नाभिजाने शिवोऽहं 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 शिवोऽहम् शिवोऽहम्। यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीनं स्वयं ज्योतिरात्मा शिवोऽहं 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 शिवोऽहम् शिवोऽहम्। महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवदान्यथा दैवतं नाभिजाने शिवोऽहं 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 शिवोऽहम् शिवोऽहम्। यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीनं स्वयं ज्योतिरात्मा शिवोऽहं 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 शिवोऽहम् शिवोऽहम्। महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवदान्यथा दैवतं नाभिजाने शिवोऽहं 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 शिवोऽहम् शिवोऽहम्। यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीनं स्वयं ज्योतिरात्मा शिवोऽहं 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 शिवोऽहम्
यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीनं स्वयं ज्योतिरात्मा शिवोऽहं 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 शिवोऽहम् शिवोऽहम् महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवदान्यथा दैवतं नाभिजाने शिवोऽहं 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 शिवोऽहम् शिवोऽहम् यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीनं स्वयं ज्योतिरात्मा शिवोऽहं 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 शिवोऽहम् शिवोऽहम् महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवदान्यथा दैवतं नाभिजाने शिवोऽहं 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 शिवोऽहम् शिवोऽहम् यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीनं स्वयं ज्योतिरात्मा शिवोऽहं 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 शिवोऽहम् शिवोऽहम् महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवदान्यथा दैवतं नाभिजाने शिवोऽहं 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 शिवोऽहम् शिवोऽहम् यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीनं स्वयं ज्योतिरात्मा शिवोऽहं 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 शिवोऽहम् शिवोऽहम् महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवदान्यथा दैवतं नाभिजाने शिवोऽहं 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 शिवोऽहम् शिवोऽहम् यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीनं स्वयं ज्योतिरात्मा शिवोऽहं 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 शिवोऽहम्
शिवोऽहम् महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवदान्यथा दैवतं नाभिजाने शिवोऽहं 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 शिवोऽहम् शिवोऽहम् यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीनं स्वयं ज्योतिरात्मा शिवोऽहं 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 शिवोऽहम् शिवोऽहम् महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवदान्यथा दैवतं नाभिजाने शिवोऽहं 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 शिवोऽहम् शिवोऽहम् यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीनं स्वयं ज्योतिरात्मा शिवोऽहं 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 शिवोऽहम् शिवोऽहम् महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवदान्यथा दैवतं नाभिजाने शिवोऽहं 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 शिवोऽहम् शिवोऽहम् यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीनं स्वयं ज्योतिरात्मा शिवोऽहं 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 शिवोऽहम् शिवोऽहम् महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवदान्यथा दैवतं नाभिजाने शिवोऽहं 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 शिवोऽहम् शिवोऽहम् यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीनं स्वयं ज्योतिरात्मा शिवोऽहं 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 शिवोऽहम् शिवोऽहम् महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवदान्यथा दैवतं नाभिजाने शिवोऽहं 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 शिवोऽहम्
स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीन स्वयं ज्योतिरात्मा शिवोऽहं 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 शिवोऽहम् शिवोऽहम् महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवदान्यथा दैवतं नाभिजाने शिवोऽहं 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 शिवोऽहम् शिवोऽहम् यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीन स्वयं ज्योतिरात्मा शिवोऽहं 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 शिवोऽहम् शिवोऽहम् महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवदान्यथा दैवतं नाभिजाने शिवोऽहं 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 शिवोऽहम् शिवोऽहम् यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीन स्वयं ज्योतिरात्मा शिवोऽहं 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 शिवोऽहम् शिवोऽहम् महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवदान्यथा दैवतं नाभिजाने शिवोऽहं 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 शिवोऽहम् शिवोऽहम् यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीन स्वयं ज्योतिरात्मा शिवोऽहं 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 शिवोऽहम् शिवोऽहम् महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवदान्यथा दैवतं नाभिजाने शिवोऽहं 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 शिवोऽहम् शिवोऽहम् यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीन स्वयं ज्योतिरात्मा शिवोऽहं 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 शिवोऽहम् शिवोऽहम्
ज्योतिरात्मा शिवोऽहं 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 महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवदान्यथा दैवतं नाभिजाने शिवोऽहं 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 शिवोऽहम् यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीन स्वयं ज्योतिरात्मा शिवोऽहं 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 शिवोऽहम् शिवोऽहम् महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवदान्यथा दैवतं नाभिजाने शिवोऽहं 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 शिवोऽहम् शिवोऽहम् यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीन स्वयं ज्योतिरात्मा शिवोऽहं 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 शिवोऽहम् शिवोऽहम् महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवदान्यथा दैवतं नाभिजाने शिवोऽहं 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 शिवोऽहम् शिवोऽहम् यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीन स्वयं ज्योतिरात्मा शिवोऽहं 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 शिवोऽहम् शिवोऽहम् महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवदान्यथा दैवतं नाभिजाने शिवोऽहं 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 शिवोऽहम् शिवोऽहम् यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीन स्वयं ज्योतिरात्मा शिवोऽहं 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 शिवोऽहम् शिवोऽहम् महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात्
शिवोऽहं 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 महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवदान्यथा दैवतं नाभिजाने शिवोऽहं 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 यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीनं स्वयं ज्योतिरात्मा शिवोऽहं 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 महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवदान्यथा दैवतं नाभिजाने शिवोऽहं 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 यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीनं स्वयं ज्योतिरात्मा शिवोऽहं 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 महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवदान्यथा दैवतं नाभिजाने शिवोऽहं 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 यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीनं स्वयं ज्योतिरात्मा शिवोऽहं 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 महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवदान्यथा दैवतं नाभिजाने शिवोऽहं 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 यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीनं स्वयं ज्योतिरात्मा शिवोऽहं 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 महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात्
यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीनं स्वयं ज्योतिरात्मा शिवोऽहं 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 महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवतान्यथा दैवतं नाभिजाने शिवोऽहं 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 यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीनं स्वयं ज्योतिरात्मा शिवोऽहं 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 महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवतान्यथा दैवतं नाभिजाने शिवोऽहं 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 यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीनं स्वयं ज्योतिरात्मा शिवोऽहं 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 महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवतान्यथा दैवतं नाभिजाने शिवोऽहं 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 यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीनं स्वयं ज्योतिरात्मा शिवोऽहं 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 महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवतान्यथा दैवतं नाभिजाने शिवोऽहं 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 यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीनं स्वयं ज्योतिरात्मा शिवोऽहं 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 शिवोऽहं
यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीनं स्वयं ज्योतिरात्मा शिवोऽहं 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 शिवोऽहम् शिवोऽहम् महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवदान्यथा दैवतं नाभिजाने शिवोऽहं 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 शिवोऽहम् शिवोऽहम् यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीनं स्वयं ज्योतिरात्मा शिवोऽहं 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 शिवोऽहम् शिवोऽहम् महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवदान्यथा दैवतं नाभिजाने शिवोऽहं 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 शिवोऽहम् शिवोऽहम् यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीनं स्वयं ज्योतिरात्मा शिवोऽहं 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 शिवोऽहम् शिवोऽहम् महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवदान्यथा दैवतं नाभिजाने शिवोऽहं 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 शिवोऽहम् शिवोऽहम् यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीनं स्वयं ज्योतिरात्मा शिवोऽहं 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 शिवोऽहम् शिवोऽहम् महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवदान्यथा दैवतं नाभिजाने शिवोऽहं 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 शिवोऽहम् शिवोऽहम् यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीनं स्वयं ज्योतिरात्मा शिवोऽहं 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 शिवोऽहम्
शिवोऽहम् महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवदान्यथा दैवतं नाभिजाने शिवोऽहं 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 शिवोऽहम् शिवोऽहम् यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीनं स्वयं ज्योतिरात्मा शिवोऽहं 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 शिवोऽहम् शिवोऽहम् महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवदान्यथा दैवतं नाभिजाने शिवोऽहं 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 शिवोऽहम् शिवोऽहम् यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीनं स्वयं ज्योतिरात्मा शिवोऽहं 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 शिवोऽहम् शिवोऽहम् महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवदान्यथा दैवतं नाभिजाने शिवोऽहं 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 शिवोऽहम् शिवोऽहम् यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीनं स्वयं ज्योतिरात्मा शिवोऽहं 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 शिवोऽहम् शिवोऽहम् महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवदान्यथा दैवतं नाभिजाने शिवोऽहं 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 शिवोऽहम् शिवोऽहम् यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीनं स्वयं ज्योतिरात्मा शिवोऽहं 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 शिवोऽहम् शिवोऽहम् महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवदान्यथा दैवतं नाभिजाने शिवोऽहं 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 शिवोऽहम्
शिवोऽहं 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 महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवदान्यथा दैवतं नाभिजाने शिवोऽहं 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 यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीनं स्वयं ज्योतिरात्मा शिवोऽहं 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 महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवदान्यथा दैवतं नाभिजाने शिवोऽहं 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 यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीनं स्वयं ज्योतिरात्मा शिवोऽहं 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 महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवदान्यथा दैवतं नाभिजाने शिवोऽहं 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 यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीनं स्वयं ज्योतिरात्मा शिवोऽहं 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 महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवदान्यथा दैवतं नाभिजाने शिवोऽहं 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 यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीनं स्वयं ज्योतिरात्मा शिवोऽहं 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 महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवदान्यथा
शिवोऽहम् यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीन स्वयं ज्योतिरात्मा शिवोऽहं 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 शिवोऽहम् शिवोऽहम् महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवदान्यथा दैवतं नाभिजाने शिवोऽहं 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 शिवोऽहम् शिवोऽहम् यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीन स्वयं ज्योतिरात्मा शिवोऽहं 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 शिवोऽहम् शिवोऽहम् महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवदान्यथा दैवतं नाभिजाने शिवोऽहं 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 शिवोऽहम् शिवोऽहम् यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीन स्वयं ज्योतिरात्मा शिवोऽहं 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 शिवोऽहम् शिवोऽहम् महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवदान्यथा दैवतं नाभिजाने शिवोऽहं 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 शिवोऽहम् शिवोऽहम् यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीन स्वयं ज्योतिरात्मा शिवोऽहं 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 शिवोऽहम् शिवोऽहम् महादेव शम्भो गिरीश त्रिशूलं स्तुयितं समस्तं विभाति यस्मात् शिवदान्यथा दैवतं नाभिजाने शिवोऽहं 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 शिवोऽहम् शिवोऽहम् यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीन स्वयं ज्योतिरात्मा शिवोऽहं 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 शिवोऽहम्
समस्तं विभाति यस्मात् शिवदान्यथा दैवतं नाभिजाने शिवोऽहं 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 शिवोऽहम् शिवोऽहम् यतो जायतेदं प्रपञ्चं विचित्रं स्थितिं याति यस्मिन् यदेकान्तमन्ते सकर्मादिहीनं स्वयं ज्योतिरात्मा